नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिगं हवामहे, प्रियाणां त्वा प्रियापतिगं हवामहे, निधीनां त्वा दिधिपतिगं हवामहे। वसोममां जानि गर्भदमातुमजासि गर्भदं हरि ओं सुमुख जगदन्त जगविलोक जगणगलमोदरा च विकटो विग्रणास विनायक दुर्मृगे दुर्गणाध्यक्षो बालचन्द्रो गजानना द्वादशदानि नामानि पठे चुनाद्वे। विद्यारमे वाच प्रवेशे निर्गमेता सङ्ग्रामे सङ्कटे च विगन्तस्य न जायते। शुक्लां वरदनं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्ते। अभिविस्तार्जित्यर्थं पूजितो या सुरासुरैः सर्वविघ्नहर तस्मै गणाधिपतये नमः। ॐ शरमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। श्रीजगदम्बाभ्य नमो नमः। ॐ श्रीनन्दीश्वराय नमो नमः। ॐ श्रीस्वामिकार्तिकाय नमो नमः। ॐ श्रीकीर्तिमुखाय नमो।